शिक्षणं वेदांगेषु प्रधानं व्याकरणं न केवलं वेदमन्त्रेषु विद्यमानानाम् अर्थावबोधनं करोति परन्तु तेषां रक्षणमपि करोति। व्याक्रियन्ते व्युत्पाद्यन्ते शब्दाः अनेनेति व्याकरणं। क व्याकरणस्य निर्वचनानि निश्चितवचनानि निर्वचनानि। एकं व्याक्रियन्ते व्युत्पाद्यन्ते प्रकृतिप्रत्ययविभागद्वारा निष्पाद्यन्ते शब्दाः अनेनेति व्याकरणं। व्याङ् इत्युपसर्गपूर्वक कृञ् धातोः करणाधिकरणयोश्च इति सूत्रेण ल्युटि प्रत्ययेन सिद्धयते व्याकरणमितीदं पदं भवति। द्वे व्याक्रियन्ते क्रियन्ते साधुशब्दाः असाधुशब्देभ्यः प्रकृतिप्रत्ययादिज्ञान महिम्ना अनेनेति व्याकरणम्। त्रीणि व्याक्रियन्ते व्युत्पाद्यन्ते शब्दाः येनेति व्याकरणम्। चत्वारि व्याक्रियन्ते परिज्ञायन्ते शब्दाः अनेनेति व्याकरणम्। पञ्च शब्दानुशासनं व्याकरणम्। क व्याकरणशिक्षणस्योद्देश्यानि भाषायाः अध्ययने व्याकरणं मार्गदर्शकं भवति। यथा भाषायाः अध्ययनम् आजीवनं प्रचलति तथैव व्याकरणस्यापि। भूगोलशास्त्रस्याध्ययने मानचित्रमेव भाषाध्ययने व्याकरणशिक्षणस्य उद्देश्यानि समानानि भवन्ति। यथा एकं विभिन्नशब्दरूपाणां शुद्धस्वरूपज्ञानं। द्वे तर्करचनाशक्तयोर्विकासः। त्रीणि व्यवहारे भाषागतगुणदोषान् पृथक्कर्तुं योग्यताप्रदानम्। चत्वारि व्याकरणनियमानां ज्ञानम्। पञ्च व्याकरणतत्त्वानि व्यवहारे प्रयोक्तुं क्षमतोत्पादनम्। षट् ध्वनितत्त्वानां परिचयः। सप्त वाक्यरचनाविषयकं ज्ञानम्। अष्ट संस्कृतभाषायाः वैशिष्ट्यविषये ज्ञानप्रदानम्। नव संस्कृते विचारान् आविष्कर्तुं क्षमतोत्पादनम्। एकं शून्यं पठितान् व्याकरणनियमान् प्रयोगे आनेतुम् अवसरस्य परिकल्पनम्। एकं स्थानप्रयत्नानुसारं वर्णानामुच्चारणम्। क आगमनपद्धतिः विधि अर्थः उदाहरणानि प्रस्तुय ततो नेयं निर्धारणनाम आगमनम्। जोसेफ लेण्डन् प्रतिपादयते यदि छात्राणां पुरतः बहून्युदाहरणानि तत्त्वानि वस्तूनि वा अस्माभिः प्रस्तूयन्ते ततः परं नियमाश्च निश्चीयन्ते तर्हि आगमनविधिरनुसर्यत इत्यर्थः। प्रयोगप्रामाण्यमवलोक्य उदाहरणानां साहाय्येन सामान्यीकृतस्य नियमस्य निर्धारणमेव आगमनविधिरिति नाम्ना व्यवह्रियते। अयमेका मनोवैज्ञानिकी पद्धतिः। अनया पद्धत्या सर्वासु भाषासु मनोवैज्ञानिकरीत्या व्याकरणम् अध्यापयितुं शक्यते। लक्ष्यं प्रदर्थ्य लक्षणपरिकल्पनाम् आगमनम्। लोके लक्ष्यमेव प्रथमं गण्यम्। असत्यवर्त्मनि स्थित्वा ततः सत्यं समीहते इति भर्तृहरिणां कथनं चरितार्थत्वे लक्ष्यं प्रथमं लक्षणं तदनुयाये इति फलते। पाणिनिना लक्ष्यमवलम्ब्यैव लक्षणमकारीत्यागमनमेव प्रक्रियाग्रन्थाः लक्ष्यप्रदर्शनार्थमेव प्रवृत्ताः। ततः लक्षणसमन्वय इति तेषां क्रमः। एवं भट्टिकाव्यमित्यादयः ग्रन्थाः आगमनविधिमनुसरन्ते। तत्र प्रयोगस्य प्राधान्यम्। न्यायशास्त्रे अपि इन्द्रियार्थसन्निकर्षजन्यज्ञानं प्रत्यक्षम् इति लक्षणमुक्त्वा यदनुव्याख्यानद्वारा सोदाहरणं विशदीक्रियते। साहित्यशास्त्रे अपि गद्यपद्यमयं काव्यं चम्पूरित्यभिधीयते इति परिकल्पनानन्तरं तथा विधस्य काव्यस्य उत्पत्तिरिति। एवमेव वाक्यं रसात्मकं काव्यं रमणीयार्थप्रतिपादकः शब्दः काव्यम् इति लक्ष्यमनुलक्षणप्रकल्पनम्। भगवान् पतञ्जलिरपि लक्ष्यलक्षणं व्याकरणम् इति आगमनविधिं स्वीकुर्वन्ति। छात्राणां पुरतः बहून्युदाहरणानि तत्त्वानि वस्तूनि वा अस्माभिः प्रस्तूयन्ते ततः परं नियमाश्च निश्चीयन्ते तर्हि आगमनविधिः अनुसर्तव्यः इत्यर्थः। प्रयोगप्रमाण्यमवलोक्य उदाहरणानां साहाय्येन सामान्यीकृतस्य नियमस्य निर्धारणमेव आगमनविधिरिति नाम्ना व्यवद्यते। तत्सम्बन्धिनी तत्त्वानि उदाहरणानि वा निरीक्ष्य तुलनां वर्गीकरणं च विधाय स्वयमेव नियमानां निर्धारणं छात्राः कुर्युः। अत्र विधौ ज्ञातादज्ञातं प्रति विशेषात् सामान्यं प्रति स्थूलात् सूक्ष्मं प्रति इत्यादीनि शिक्षणसूत्राण्यन्तर्निहितानि वर्तन्ते। इति आङ्ग्लधातोः अङ्गीकरणं तत् इति व्यवह्रियते। माध्यमेन या पद्धतिः प्रचलति सा आगमनपद्धतिः इति व्यवह्रियते। समानधर्मसहितपदसमूहान् समानवर्गेषु वर्गीकृत्य छात्राणां साहाय्येन तानि श्यामफलके लेखापनीयानि। यथा नर इन्द्र नरेन्द्र, देव इन्द्र देवेन्द्रः, लङ्का ईश लङ्केशः, पुरुष उत्तमः पुरुषोत्तमः, यथा उच्चितं यथोचितं, महाऋषिः महर्षे। अत्र प्रथमपदस्यान्ते विद्यमान अज्वर्णः कः? द्वितीयपदस्यादौ विद्यमान अज्वर्णः कः इति प्रष्टव्यः। प्रतिपूर्वपदस्यान्ते ह्रस्व दीर्घ अकारः स्यात्। प्रत्युत्तरपदस्य आदिमवर्ण अज्वर्णेषु क अपि वर्णः स्यात्। आ इ ए आ ओ आ रे अर्। ह्रस्व दीर्घ अकारस्य ह्रस्व दीर्घ ए उरे वर्णाः परतो भवन्ति चेत् क्रमशः ए ओ अर् आदेशाः भवन्ति।
एतदपि छात्रैः स्वयं निष्कासनीयम्। आगमनविधेः सोपानानि अत्र प्रमुखतया चत्वारि पदानि शिक्षणोपयोगीनि अनुश्रेयन्ते। यथा 1. उदाहरणप्रस्तावः छात्राणां समक्षं समानोदाहरणानि प्रस्तुयात् शिक्षकः। व्याकरणशिक्षणावसरे अध्यापकः गणेशः छात्रोपस्थिते महर्षे शब्दान् प्रस्तौते। छात्राः सावधानम् उदाहरणानि शृण्वन्ते, पश्यन्ते, पठन्ति च। 2. निरीक्षणं प्रस्तुततत्त्वानां तुलनात्मकं निरीक्षणमेव द्वितीयं पदं भवति। प्रस्तुतोदाहरणे छात्राः विश्लिष्य विवेचयन्ते। 3. नियमनिर्धारणं तत्त्वानां निरीक्षणात् परं नियमपरिकल्पननामेव तृतीयं पदम्। पूर्वोक्तान् शब्दान् विच्छिद्य नियमं परिकल्पयन्ते। अकाराकाराभ्यां सह इकारैकारयोः मेलनेन एकारः एकादेशः भवति। एवम् अकाराकाराभ्यां सह उकारयोः मेलनेन ओकारः भवति। तथा अकाराकाराभ्यां सह ऋकारस्य मेलनेन र इति च भवति इति नियमं निर्धारयन्ते। 4. परीक्षणं निर्धारितस्य नियमस्य लक्ष्ये पुनः परीक्षणमेव चतुर्थसोपानम्। यथा उपेन्द्र, गङ्गोदकं, राजर्षे इत्यादि नवोदाहरणैः स्वीकृतं नियमं परीक्ष्य प्रमाणयन्ते। आगमनपद्धत्याः गुणाः। 1. छात्राः सूत्राणि सूत्रार्थानि च स्वयं जानीयुः। 2. सूत्रनिर्माणं परिभाषानिर्माणं च स्वयं क्रियते, अतः बहुकालपर्यन्तं विस्मर्तुमवकाशो नास्ति। 3. सूत्राणि परिभाषाश्च स्वयं निर्मिता इति हेतोः कण्ठस्थीकरणस्यावश्यकता नास्ति। 4. उदाहरणान्याधारीकृत्य व्याकरणाध्यापनं प्रचलेत्। 5. अनया व्याकरणाध्ययने छात्राः अभिरुचिं प्रदर्शयेयुः। 6. स्वयं कृते अधिकतया प्राधान्यं भवेत्। 7. सन्दर्भानुसारं व्याकरणमधीयते। 8. पाठ्यपुस्तकानां साहाय्येन व्याकरणाध्ययनं भवते, अतः अध्ययने छात्राः भीता न भवेयुः। 9. व्याकरणाध्ययनाय एषा सुलभा पद्धतिः। 1.0. लक्ष्यं प्रदर्थ्य लक्षणं कल्प्यते, अतः छात्राः रुचिं प्रदर्शयेयुः। 1.1. छात्राः अत्यन्तं सक्रियाः भवन्ते। आगमनपद्धत्यां विद्यमानाः दोषाः। 1. अध्यापकानां कृते क्लेशः अधिकः भवति अस्यां पद्धत्यां। 2. शास्त्रगतानि उदाहरणानि ज्ञातुमवकाशो नास्त्यस्यां। 3. व्याकरणशिक्षणे समयः बहु अपेक्षितः भवेदस्यां पद्धत्यां। 4. सम्बद्धोदाहरणानामनुस्मरणमपि क्लेशः भवेत् छात्राणां। ख. निगमनविधिः। अर्थलक्षणमनुलक्ष्य प्रदर्शननां निगमनविधिरिति जोसफ लेण्डन् स्पष्टयते। शिक्षणं निगमनविधिद्वारा प्रथमं परिभाषा नियमो वा पाठ्यते, ततः सावधानमर्थव्याख्याय प्रयोगान् प्रदर्श्य तत्त्वानि स्पष्टीक्रियन्ते इति। अस्मिन् विधावध्यापकः प्रथमं नियमान् समुपस्थापयते, काचनोदाहरणानि प्रदर्थ्य उक्तनियमान् लक्ष्ये समन्वेते, लक्षणात् लक्ष्यं प्रति गच्छति निगमनविधिः। नियमान् प्रस्तुय प्रयोगप्रदर्शनं निगमनं भवति। लक्षणमनुलक्ष्य प्रदर्शननां निगमनविधिरिति। वस्तुतः आगमन-निगमनपद्धत्योर्मध्ये विरोधः न भवति। आगमनपद्धत्याः कृते निगमनपद्धतिः पूरका भवितुमर्हति। सूत्रं सम्पूर्णतयावगाहनपर्यन्तम् आगमनपद्धतिराश्रयणीया, तदनन्तरं निगमनपद्धतिः आश्रयणीया। निगमनपद्धतेः परम्परागतपद्धतिः, सूत्रपद्धतिः, लक्षणपद्धतिरिति नामान्तराणि सन्ति इति आङ्ग्लभाषायाः धातुः अस्य मूलं। तेन प्रचलन्ते। सूत्रमनुसृत्य लक्ष्यानुस्मरणम् इति अस्यार्थः भवति। विधिरयं सामान्याद्विशेषं प्रति, काल्पनिकात् सत्यं प्रति, स्थूलात् सूक्ष्मं प्रति इत्यादीनि शिक्षणसूत्राण्याश्रित्य वर्तते। उपरि निर्दिश्यनां समालोचनेनेदं स्पष्टं प्रतीयते यत् निगमननां नियमानां, सूत्राणां, लक्षणानां वा प्रस्तावानन्तरम् उदाहरणरूपेण प्रयोगप्रदर्शनमेवेति। यथा एको यणचे इत्यत्र एकः स्थाने यण् स्यात् चे परे इति नियममुक्त्वा प्रति अपै इत्युदाहरणे नियमस्य समन्वयः क्रियते निगमनविधौ। निगमनविधिसोपानानि। अस्य विधेः प्रयोगः क्रमबद्धरूपेण कानिचन सोपानान्याश्रित्य क्रियते। तत्र क्रमे अधोलिखितपदानि भवितुमर्हन्ते। 1. नियमः छात्राणां पुरतः कस्यचित् नियमस्योपस्थापनं क्रियते। यथा शिक्षकः नमः स्वस्ति स्वाहा स्वधा अलं बषट्योगाच इति नियममुपस्थापयते। 2. स्पष्टीकरणम् उक्तनियमस्य सरलैः वाक्यैः स्पष्टतया प्रतिपादनमेव भवति। यथा पूर्वोक्तस्य सूत्रस्य स्पष्टप्रतिपादनम् एवं भवितुमर्हति। नमः, स्वस्ते, स्वाहा, स्वधा, अलं, वपट् इति पदानां योगे चतुर्थी विभक्तिरेव भवति। 3. प्रयोगप्रदर्शनम् उक्तनियमस्य लक्ष्ये समन्वयः अत्र क्रियते। यथा प्रकृतोदाहरणे शिक्षकः हरये नमः, पुत्राय स्वस्ते, अग्नये स्वाहा,
पितृभ्यः स्वधा इन्द्राय वषट् इति प्रयोगान् प्रदर्श्य पूर्वोक्तं नियमं समन्वयते। ततः नियमं स्पष्टयति च। चत्वारे पुनः परीक्षणं पृथगुदाहरणं प्रस्तुय नियमस्य परीक्षणं विधीयते। यथा व्यवहारे येषां शब्दानां योगे नियमः कथं प्रवर्तते इति दर्शयितुं शिक्षकः व्यावहारिकाणि वाक्यानि उपस्थापयते। शिवाय नमः, शिष्याय स्वस्ते, ब्रह्मणे नमः इति व्यवहारान् प्रदर्श्य नियमस्य पुनः परीक्षणं कारयते। उदाहरणानि प्रस्तौतुं छात्रान् प्रेरयते। निगमनपद्धत्याः गुणाः। 1. अनया पद्धत्या स्पष्टतया व्याकरणमध्यापयितुं शक्यते। 2. छात्राः अनया पद्धत्या व्याकरणनियमान् ज्ञात्वा सुशब्दापशब्दनिर्णायकाः भवितुं शक्नुवन्ति। 3. एषा मनोविज्ञाननियमविरुद्धा तथापि उच्चकोटौ विद्यमानाः बहवः वैयाकरणाः अनया पद्धत्या एव व्याकरणमधीत्य प्रख्याताः जाताः। 4. अनया पद्धत्या व्याकरणमधीताश्छात्राः भाषागताशुद्धिः न्यूनं कुर्युः। अल्पं लिखतु वदतु वा तेषां लेखने पठने च दोषाः न स्युः। 5. अस्यां भाषायां विशिष्टज्ञानसम्पादनार्थम् एषा पद्धतिरावश्यकी इति। 6. अध्यापकस्य कार्यं सरलीकरोति। 7. छात्राः सक्रियाः भवन्ति, अल्पीयसि काले ज्ञानं प्रापयन्ति। 8. स्मरणशक्तिः वर्धयते, अतः छात्राः नियमान् कण्ठस्थं कुर्वन्ति। निगमनपद्धत्याः दोषाः। 1. पद्धतिरेषा अमनोवैज्ञानिकी। 2. अस्यां पद्धत्यां संज्ञा, परिभाषा, सूत्राणि च अत्यधिकानि भवन्ति, अतः एतेषां सर्वेषां कण्ठस्थीकरणं बहुक्लेशकरमेव। 3. अनया पद्धत्या छात्राः व्याकरणम् अध्येतुम् अभिरुचिं न प्रदर्शयेयुः। 4. व्याकरणाध्ययने छात्राः बहून् क्लेशानुभवेयुः। 5. नीरसतामुत्पादयति च। विस्तृतरूपे व्याकरणशास्त्रशिक्षणं पश्यन्तु।